चैनल प्रेक्षक महाशयలకు స్వాగతం శ్రీ సత్యనారాయణ స్వామి అష్టోత్ర శతనామావళి ఓం సత్యదేవాయ నమః ఓం సත්‍యాత్మనే నమః ఓం సత్యభూతాయ నమః ఓం సత్యపురుషాయ నమః ॐ सत्यनाथाय नमः ॐ सत्यसाक्षिणे नमः ॐ सत्ययोगाय नमः ॐ सत्यज्ञानप्रियाय नमः ॐ सत्यनिधये नमः ॐ सत्यसम्भवाय नमः ॐ सत्यप्रभवे नमः ॐ सत्येश्वराय नमः ॐ सत्यकर्मणे नमः ॐ सत्यपवित्राय नमः ॐ सत्यमङ्गलाय नमः ॐ सत्यगर्भाय नमः ॐ सत्यप्रजापतये नमः ॐ सत्यविक्रमाय नमः ॐ सत्यसिद्धाय नमः ॐ सत्यसिद्धाय नमः ॐ सत्याच्युताय नमः ॐ सत्यवीराय नमः ॐ सत्याच्युताय नमः ॐ सत्यवीराय नमः ॐ सत्यबोधाय नमः ॐ सत्यधर्माय नमः ॐ सत्याग्रजाय नमः ॐ सत्यसन्तुष्टाय नमः ॐ सत्यवराहाय नमः ॐ सत्यपारायणाय नमः ॐ सत्यपूर्णाय नमः ॐ सत्यौषधाय नमः ॐ सत्यशाश्वताय नमः ॐ सत्यप्रवर्धनाय नमः ॐ सत्यविभवे नमः ॐ सत्यविभवे नमः ॐ सत्यज्येष्ठाय नमः ॐ सत्यश्रेष्ठाय नमः ॐ सत्यविक्रमणे सत्य नमः ॐ सत्यधन्विने नमः ॐ सत्यमेधाय नमः ॐ सत्यधीशाय नमः ॐ सत्यक्रतवे नमः ॐ सत्यकालाय नमः सत्यवत्सलाय नमः ॐ सत्यवसवे नमः ॐ सत्यमेघाय नमः ॐ सत्यरुद्राय नमः ॐ सत्यब्रह्मणे नमः सत्यामृताय नमः ॐ सत्यवेदाङ्गाय नमः ॐ सत्यचतुरात्मने नमः ॐ सत्यभोक्त्रे नमः ॐ सत्यशुचये नमः ॐ सत्यार्जिताय नमः ॐ सत्येन्द्राय नमः ॐ सत्यसङ्गराय नमः ॐ सत्यस्वर्गाय नमः ॐ सत्यनियमाय नमः ॐ सत्यमेधाय नमः ॐ सत्यवेद्याय नमः ॐ सत्यपीयूषाय नमः ॐ सत्यमयाय नमः ॐ सत्यमोहाय नमः ॐ सत्यसुरानन्दाय नमः ॐ सत्यसागराय नमः ॐ सत्यतपसे नमः ॐ सत्यसिंहाय नमः ॐ सत्यमृगाय नमः सत्यलोकपालकाय नमः ॐ सत्यस्थिताय नमः ॐ सत्यदिक्पालकाय नमः ॐ सत्यधनुर्धाय नमः ॐ सत्यम्बुजाय नमः ॐ सत्यवाक्याय नमः ॐ सत्यगुरवे नमः ॐ सत्यन्यायाय नमः ॐ सत्यसाक्षिणे नमः ॐ सत्यसंवृत्ताय नमः ॐ सत्यसम्प्रदाय नमः ॐ सत्यवह्नये नमः ॐ सत्यवायुवे नमः ॐ सत्यशिखराय नमः ॐ सत्यानन्दाय नमः ॐ सत्याधिराजाय नमः ॐ सत्यश्रीपादाय नमः ॐ सत्यगुह्याय नमः ॐ सत्योदराय नमः ॐ सत्यहृदयाय नमः सत्यकमलाय नमः ॐ सत्यनालाय नमः ॐ सत्यहस्ताय नमः ॐ ॐ सत्यबाहवे नमः ॐ सत्यमुखाय नमः ॐ सत्यजिह्वाय नमः ॐ सत्यदंष्ट्राय नमः ॐ सत्यनासिकाय नमः ॐ सत्यचक्षसे नमः ॐ सत्यशिरसे नमः ॐ सत्यनासिकाय नमः ॐ सत्यश्रोताय नमः ॐ सत्यचक्षसे नमः ॐ सत्यशिरसे नमः ॐ सत्यमुकुटाय नमः ॐ सत्याम्बराय नमः ॐ सत्याभरणाय नमः ॐ सत्यायुधाय नमः ॐ सत्यश्रीवल्लभाय नमः ॐ सत्यगुप्ताय नमः ॐ सत्यपुष्कराय नमः ॐ सत्यधृताय नमः ॐ सत्यभामारताय नमः ఓం సత్య గృహ యుధాయ నమ ఇది శ్రీ సత్యనారాయణ అష్టోత్తర శతనామావళి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా మాకు తెలియజేయండి అలాగే